for recording. Hare Krishna. We are learning Srimad Bhagavatam, 12th canto. Let us learn from 12.3.52. Hare Krishna, repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Krute Yat Dhyayataha Dhyayataha Vishnum Vishnum Tretayam Tretayam Yajataha Yajataha Makhaihi Makhaihi Dwapare Dvapare Paricharyayam Paricharyayam Kalau Kalau Tat Tat Harikirtanat Harikirtanat. Translation. Whatever result was obtained in Satya Yuga by meditating on Vishnu, in Treta Yuga by performing sacrifices, and in Dwapar Yuga by serving the Lord's lotus feet, can be obtained in Kali Yuga simply by chanting the Hare Krishna Maha Mantra. Let us learn this shloka. Krute yad dhyayato Vishnum Krute yadhyayato Vishnum Tretayam yajato makhaihi Tretayam Makhaihi Dwapare paricharyayam Dvaparicharyayam kalau tadhari kirtanat. Kalau Tat Kirtanat. एक्चुअली हरि है लेकिन तद्धरि ऐसा करके जोड़कर हो जाएगा. कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः. कृते यद्ध्यायते विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरि कीर्तनात्. द्वापरे परिचर्यायां कलौ हरिकीर्तनात्. हरि शब्द दिखना चाहिए इसलिए तद को जोड़ दे दो. तद्धरि बोला तो हरि नहीं आएगा, एच साइलेंट हो जाएगा. कलौ तद हरि कीर्तनात्. पूरा श्लोक. कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरि कीर्तनात्. कृते यद्ध्यायते विष्णुं त्रेतायां यजतो मखैः परिचर्यायां कलौ हरिकीर्तनात्. कृते यद्ध्यायतो विष्णुं कृते यद्ध्यायतो विष्णुं कृते यद्ध्यायतो विष्णुं कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः त्रेतायां यजतो मखैः त्रेतायां यजतो मखैः त्रेतायां यजतो मखैः
द्वापरे परिचर्यायाम् द्वापरे परिचर्यायाम् द्वापरे परिचर्यायाम् द्वापरे परिचर्यायाम् कलौ तद्धरिकीर्तनात् कलौ तद्धरिकीर्तनात् कलौ तद्धरिकीर्तनात् कलौ तद्धरिकीर्तनात् कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः कृते यज्ञायते विष्णुं त्रेतायां यजतो मखैः कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः कृते यज्ञायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् पूरा श्लोक कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् कृते यज्ञायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् कृते यद्ध्यायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् कृते यज्ञायतो विष्णुं त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात् हरे कृष्ण। अगला श्लोक ग्लोरीज ऑफ श्रीमद् भागवतम चैप्टर 13 12.13.1। ये श्लोक हमने सीखा है कहाँ, किसी को याद है? ये ब्रह्म वरुणेन्द्र गीता ये गीता ध्यानम गीता ध्यान श्लोका में लास्ट श्लोक है। ओके, इस प्रभु जी सो वी विल सिंग इन दैट सेम ट्यून। थोड़ा बड़ा श्लोक है। सुतः उवाच सूतमुवाच यम यं ब्रह्मा ब्रह्मा वरुण इंद्र रुद्र मरुतः वरुण इंद्र रुद्र मरुतः स्तुन्वन्ति दिव्यैः स्तवैः वेदैः स अंग पदक्रम उपनिषदैः गायन्ति यं सामगाः ध्यान अवस्थित तत् गतेन मनसा पश्यन्ति यं योगिनः यस्य अन्तं
न विदुः न विदुः सुर असुरगणाः सुर असुरगणाः देवाय देवाय तस्मै तस्मै नमः. नमः. Let us see the translation. Suta Goswami said, unto that personality whom Brahma, Varuna, Indra, Rudra and the Maruts praise by chanting transcendental hymns and reciting the Vedas with all their corollaries, Padakramas and Upanishads, to whom the chanters of the Samaveda always sing, whom the perfected yogis see within their minds after fixing themselves in trance and absorbing themselves within him, and whose limit can never be found by any demigod or demon. Unto that supreme personality of Godhead, I offer my humble obeisances. Let us relearn the sloka. Suta uvacha. सूत उवाच Suta uvacha. सूत उवाच Yam Brahma Varunendra Rudra Marutaha यं ब्रह्मा वरुणेन्द्र वरुणेन्द्ररुद्रमरुतः Tunvanti Divyai Stavaihi सुन्वन्ति दिव्यैस्तवैः Vedai Sangabada Kramopanishadaihi वेदैः साङ्गपदक्रमोपनिषदैः Vedai Sangapad Kramopanishadaihi वेदैः साङ्गपदक्रमोपनिषदैः Gayanti Yam Samagaha गायन्ति यं समगाः Dhyanavastita Tadgatena Manasa ध्यानावस्थितेन मनसा मनसा Pashyanti Yam Yoginaha पश्यन्ति यं योगिनः Yasyantam na vidu surasura-gana यस्यान्तं न विदुः Devaya Tasmai Namaha. देवाय तस्मै नमः Yam Brahma Varunendra Rudra Marutaha Stunvanti Divyai Stavaihi यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः Yam Brahma Varunendra Rudra Marutaha Stunvanti Divyai Stavaihi यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः Vedai Sanga Pada Kramopanishadaihi Gayanti Yam Samagaha वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः Vedai Sanga Pada Kramopanishadaihi Gayanti Yam Samagaha वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः Dhyanavastita Tadgatena Manasa Pashyanti Yam Yoginaha ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः Dhyanavastita Tadgatena Manasa Pashyanti Yam Yoginaha
ध्यानावस्थिततेन मनसा पश्यन्ति योगिनः यस्यान्तं न विदुः देवाय तस्मै नमः। यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। यस्यान्तं न विदुः देवाय तस्मै नमः। यस्यान्तं न विदुः देवाय तस्मै नमः। दो लाइन। यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः देवाय तस्मै नमः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः देवाय तस्मै नमः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः देवाय तस्मै नमः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः तस्मै नमः। पूरा श्लोक। यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः देवाय तस्मै नमः। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः देवाय तस्मै नमः। One more time. Yam Brahma Varunendra Rudra Marutah Stunvanti Divyaistavaihi Vedai Sangapadakramopanisadaihi Gayanti Yam Samagaha Dhyanavasthitatadgatena Manasa Pashyanti Yam Yoginaha Yasyantam Navidu Suragana देवाय तस्मै नमः। यं ब्रह्मा वरुणेन्द्र स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न देवाय तस्मै। ध्यान श्लोका का ट्यून में रहेगा।
I will sing once entire shloka, then we will break the shloka into 8 parts and learn it. Yam Brahma Varunendra Rudra Marutaha Sunvanti Divyaistavaihi Vedai Sangabada Kramopanishadaihi Dayanti Yam Samagaha Dhyanavastita Tadgatena Manasa Pashyanti Yam Yoginaha Yasyantam Navidu Sura Suragana Devaya Tasmai Namaha. Now this is set to the tune of Bhagavad Gita, Trishtup Chandas. So all of you repeat after me. Yam Brahma Varunendra Rudra Marutaha Yam Brahma Varunendra Rudra Yam Brahma Varunendra Rudra Marutaha Yam Brahma Varunendra Rudra Tunvanti Divyaistavaihi Tunvanti Divyaistavaihi Vedai Sangabada Kramopanishadaihi Vedai Sangabada Kramopanishadaihi Gayanti Yam Samagaha Gayanti Yam Samagaha Dhyanavastita Tadgatena Manasa Dhyanavastita Tadgatena Manasa Pashyanti Yam Yoginaha Pashyanti Yam Yoginaha Yasyantam Navidu Sura Suragana Yasyantam Navidu Sura Suragana Devaya Tasmai Namaha Devaya Tasmai Namaha Line by line. Yam Brahma Varunen आजा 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 ऊपर ऊपर है ना हवा ले ले बे पहले ऊपर ऊपर जा ऊपर चल लेना बाउंस we will further continue the tune class in the next class. Okay. Let us conclude today's class by saying Hare Krishna together.